ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्
तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्।
ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्
തന്നോ സൂര്യപ്രചോദയാത്.